तर्कसङ्ग्रहे प्रत्यक्षखण्डः। प्रस्तावना। मानाधीनामेयसिद्धिः अर्थात् प्रमाणमन्तरा प्रमेयस्य सिद्धिः नैव सम्भवति इत्यतः न्यायसूत्रकारैः अक्षपादैः आदौ प्रमाणपदार्थस्य उल्लेखः कृतः। तच्च प्रमाणकरणम् एव। प्रमाकरणमेव। न्यायसिद्धान्ते प्रत्यक्षानुमान मानोपमान शब्दभेदेन चत्वारि प्रमाणानि सन्ति। अत्र प्राथम्येन प्रत्यक्षप्रमाणं निरूपयति ग्रन्थकारः। अतः अस्मिन् पाठे वयं प्रत्यक्षप्रमाणं पठामः। मङ्गलपद्यं मूलं। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थम् इष्टदेवता नमस्कारात्मकं मङ्गलं शिष्यशिक्षार्थं ग्रन्थादौ निबध्नाति निधायेति। हृदि विश्वेशं निधाय गुरुवन्दनं च विधाय बालानां सुखबोधाय तर्कसङ्ग्रहः क्रियते इति अन्वयः। तर्काणां पदार्थानां संग्रहः तर्कसङ्ग्रहः। बालामित्यत्र बालाः के बालानाम् इत्यत्र बालाः के इति अधीतव्याकरणादिशास्त्राः अनधीतन्यायशास्त्राः बालाः इति। उद्देशलक्षणपरीक्षा विभागः मूलं। त्रिविधा चास्य शास्त्रस्य प्रवृत्तिरुद्देशो लक्षणं परीक्षा चेति। उद्देशस्तु नाममात्रेण वस्तु संकीर्तनं। तच्च अस्मिन् एव सूत्रं कृतं। अस्मिन्नेव सूत्रे कृतं। लक्षणत्वसाधारणधर्मवचनं। साधारणधर्मवचनं यथा गोः लक्षणं तु साधारणधर्मवचनं यथा गोः लक्षणं तु असाधारणधर्मवचनं यथा गोः सास्नादिमत्वं लक्षितस्य लक्षणम् उपपद्यते न वेत्ति न वा इति विचारः परीक्षा। तेन एते लक्षणपरीक्षे प्रमाणादीनां तत्त्वज्ञानार्थं कर्तव्ये। अनुद्दिष्टेषु पदार्थेषु न तेषां लक्षणानि प्रवर्तन्त निर्विषयत्वात्। अलक्षितेषु च तत्त्वप्रतीति अभावः कारणाभावात्। अतः पदार्थव्युत्पादनाय प्रवृत्तस्य शास्त्रस्य उभयथा प्रवृत्तिः उद्देशो लक्षणं च। परीक्षायाः तु न नियमः। नामधेयेन पदार्थनामाभिधानम् उद्देशः। उद्दिष्टस्य पदार्थानाम् अभिधानम् उद्देशः। उद्दिष्टस्य स्वपरजातिव्यावर्तको धर्मः लक्षणं। लक्षितस्य यथा लक्षणं विचारः परीक्षा। अस्मद्गुरुपरम्परायै नमो नमः। नवद्रव्याणां लक्षणविवेचनम् इति प्रतीकः विषयवस्तु। मूलग्रन्थः तत्तद्द्रव्याणि पठतु। तत्तद्द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव। तत्र पृथिवी तत्र गन्धवती पृथिवी सा द्विविधा नित्या अनित्या च। नित्या परमाणुरूपा अनित्या कार्यरूपा पुनस्त्रिविधा शरीरेन्द्रियविषयभेदात् शरीरमस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं तच्च नासाग्रवर्ती विषयो मृत्पाषाणादिः। तत्र द्रव्याणि तत्र चेत् सप्तपदार्थानां मध्ये सप्तपदार्थाः द्रव्यगुणकर्मसामान्ये
तत्र प्रथमं द्रव्यं द्रव्याणि कति तद्वक्ति तत्तद्द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि इति नवैव द्रव्याणि नवापेक्षया अधिकोऽपि नास्ति अधिकमपि नास्ति न्यूनमपि नास्ति नव एव इत्यर्थः नाम द्रव्यत्वं पृथिव्यादि नवसु एव वर्तते अन्यत्र कुत्रापि नास्ति तदेव उपपादयन्ति खलु द्रव्यत्वं पृथिव्यादि नव अन्यतमत्वव्याप्यम् इति व्याप्तिलाभाय नवेति संख्या तथा पूर्वमुक्तं तद्वदेव अत्रापि पृथिवी आपः तेजः वायुः आकाशः कालः दिक् आत्मा च मनः च इति पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि तत्र प्रकारः दर्शितः द्रव्याणां मध्ये तु प्रथमा पृथिवी तस्य स्वरूपं वक्तव्यं लक्षणं वक्तव्यं तस्मिन् लक्षणं सम्भवति वा न वा इति परीक्षापि विचारः अपि कार्यः अतः प्रथमस्य द्रव्यस्य साक्षात् लक्षणमेव वक्ति तत्र गन्धवती पृथिवी तत्र द्रव्याणां मध्ये पृथिवी या वर्तते सा गन्धवती नाम गन्धवत्वं पृथिव्याः साधारणो धर्मः नाम लक्षणम् पृथिव्यामेव विद्यमानः धर्मः गन्धवत्वम् पृथिवी इतरेषु जलादिषु गन्धवत्वं नास्ति एकस्यामेव पृथिव्यामेव विद्यमानः अयं धर्मः असाधारणो धर्मः गन्धवती पृथिवी इत्याकारकेन वाक्येन लक्षणवाक्येन किं लक्षणं सिद्धं भवति इति दर्शयति गन्धवत्वं पृथिव्याः लक्षणम् कस्य लक्षणम् उच्यते पृथिव्याः अतः सा पृथिवी लक्ष्या भवति लक्षणस्य यः विषयः सः लक्ष्यः लक्षणस्य इदानीं विषयभूता पृथिवी अतः पृथिवी लक्ष्या लक्षणं किम् असाधारणधर्मः कः यद्गन्धवत्वम् अतः पृथिवी लक्ष्या गन्धवत्वं लक्षणं लक्ष्ये यद् विशेषणं तद् लक्ष्यतावच्छेदकं भवति लक्ष्ये यद् विशेषणं तत् लक्ष्यतायाः अवच्छेदकं भवति लक्ष्यं किं पृथिवी पृथिव्यां विशेषणं किं पृथिवीत्वम् अतः पृथिवीत्वं लक्ष्यतावच्छेदकं तदेव दर्शितं पृथिवीत्वं लक्ष्यतावच्छेदकम् पश्यतु अत्र लक्ष्या पृथिवी विशेषणं लक्ष्यतावच्छेदकम् अत्र लक्ष्या पृथिवी अग्रे अग्रिम प्रघट्टे लक्ष्यः आपः जलम् लक्ष्याः आपः भवति नाम लक्ष्यं जलम् ततोप्यग्रे लक्ष्यं तेजः परन्तु लक्ष्यं
सर्वं भवितुमर्हति, परन्तु अवच्छेदकधर्मः एकैकस्यापि भिन्नः भिन्नः। तत्तत् अत्र तु पृथिवीत्वम् अवच्छेदकधर्मः, तत्र जलत्वम् अवच्छेदकधर्मः, तेजसि अवच्छेदकधर्मः तेजस्त्वं। परन्तु त्रिषु अपि लक्ष्यता वर्तते। लक्ष्यता यद्यपि समाना, परन्तु लक्ष्यतायाः अवच्छेदकधर्मः यो भवति, लक्ष्यस्य विशेषणं तत्तु भिन्नं भिन्नं भवति। अतः लक्ष्या पृथिवी इत्युक्त्वा अत्र लक्ष्यतावच्छेदकं पृथिवीत्वम् इत्युक्तम्। यदि लक्ष्यं जलं भवति लक्ष्यतावच्छेदकं तदानीं जलत्वम्। यदि लक्ष्यं तेजः भवति तदानीं लक्ष्यतावच्छेदकं तेजस्त्वम्। अतः उक्तं लक्ष्ये यद्विशेषणं यः प्रकारः तः सः लक्ष्यतायाः अवच्छेदको भवति। इदानीं लक्ष्या पृथिवी, लक्ष्ये तु पृथिवीत्वं विशेषणं भवति। अतः पृथिवीत्वं लक्ष्ये विद्यमान नाम लक्ष्यभूतपृथिव्यां विद्यमानलक्ष्यतायाः कृते अवच्छेदकधर्मो भवति। नाम पृथिवीत्वावच्छिन्ना लक्ष्यता पृथिव्यामस्ति, जलत्वावच्छिन्ना लक्ष्यता जले वर्तते, तेजस्त्वावच्छिन्ना लक्ष्यता तेजसि वर्तते। अतः यद्यपि लक्ष्यता त्रिषु विद्यमाना समाना, परन्तु अवच्छेदकधर्मेण तिस्रः अपि लक्ष्यताः भिन्नाः भिन्नाः भवन्ति। यत् जले विद्यमाना लक्ष्यता जलत्वावच्छिन्ना, पृथिव्यां विद्यमाना लक्ष्यता पृथिवीत्वावच्छिन्ना, एवञ्च तेजसि विद्यमाना लक्ष्यता तेजस्त्वावच्छिन्ना, तेजस्त्वेन विशिष्टा इत्यर्थः अवच्छिन्ना इति। एवञ्च यद्यपि लक्ष्यता एका एव, परन्तु सा लक्ष्यता तद्गत विशेषण धर्मेण अवच्छिद्यते, पृथक् क्रियते। अतः अवच्छेद साधनम् अवच्छेदकः, अवच्छिद्यते अनेन इति अवच्छेदकः। यत् पृथिवीत्वरूप अवच्छेदकधर्मेण पृथिवीगता लक्ष्यता अवच्छिद्यते, पृथक् क्रियते। कस्मात् पृथक् क्रियते? जलगतलक्ष्यतातः पृथक् क्रियते, तेजोगतलक्ष्यतातः पृथक् क्रियते, अवच्छिद्यते अनेन इति अवच्छेदकः। अतः लक्ष्य पृथिवीत्वम् अवच्छेदकम्, लक्ष्यता अवच्छिन्ना इत्यर्थः। केन अवच्छिन्ना? अवच्छेदकेन अवच्छिन्ना, नाम पृथिवीत्वेन अवच्छिन्ना इत्यर्थः, विशिष्टा। अतः दर्शितं पृथिवीत्वं लक्ष्यतावच्छेदकं, पृथिवीत्वावच्छिन्ना लक्ष्यता, लक्ष्यता पृथिवीत्वेन अवच्छिन्ना। जले लक्ष्यता जलत्वेन अवच्छिन्ना, तेजसि लक्ष्यता तेजस्त्वेन अवच्छिन्ना। अतः लक्ष्यता तद्गत अवच्छेदक धर्मेण अवच्छिद्यते, पृथक् क्रियते, भिद्यते इत्यर्थः। तर्हि गन्धवती पृथिवी इत्युक्तं खलु। गन्धवती इति चेत् वतु प्रत्ययः तत्र अस्ति। तस्य कोऽर्थः? गन्धः अस्याम् अस्ति इति गन्धवती। अस्यां नाम कस्यां? पृथिव्यां। गन्धः अस्याम् अस्ति इति गन्धवती। गन्धवती इति शब्देन कः उच्यते? पृथिवी एव उच्यते।
नाम गन्धः अस्मिन् अस्ति, अस्मिन् अस्याम् अस्ति, अस्याम् चेत् पृथिव्यां, तर्हि पृथिवी अधिकरणं, गन्धः आधेयः, गन्धः एवञ्च पृथिवी अनयोः आधाराधेयभावः सम्बन्धः है ना। आधारः नाम अधिकरणम् इत्यर्थः। कस्य अधिकरणं? गन्धस्य अधिकरणं। कः? पृथिवी। का पृथिवी? तर्हि गन्धः आधेयो भवति, पृथिवी अधिकरणं भवति, अधिकरणे अधिकरणता धर्मः वर्तते, आधेये आधेयता धर्मः भवति। यथा पृथिव्यां लक्ष्यता वर्तते तथा आधेये आधेयता भवति, है ना। यथा लक्ष्ये लक्ष्यता वर्तते तथा अधिकरणे अधिकरणता अपि वर्तते। आधारे आधारता, आधारे आधारता अपि वर्तते। एवञ्च आधाराधेय भावः अनयोः सम्बन्धः। यथा आधाराधेय भावः अनयोः पृथिवी गन्धयोः वर्तते तथा आधाराधेय भावः अग्रे जल शीतस्पर्शयोः अपि अस्ति, ततोप्यग्रे तेज उष्णस्पर्शयोः अपि वर्तते। आधाराधेयमेव खलु तत्रापि अस्ति। यतोहि उष्णस्पर्शवत् तेजः, शीतस्पर्शवत्यः आपः, वतु प्रत्ययः एव तत्रापि उच्यते। परहितस्पर्शवान् वायुः। एवञ्च आधेये आधेयता अस्ति, आधारे आधारता वर्तते। यथा लक्ष्ये लक्ष्यता वर्तते तथा अत्र आधेयः कः? आधेयः गन्धवत्वं, गन्धः, गन्धः, आधेयः गन्धः, आधेयता गन्धे अस्ति। यथा लक्ष्या पृथिवी लक्ष्यता पृथिव्यां वर्तते तथा आधेया आधेयः गन्धः आधेये गन्धे आधेयता वर्तते। आधेये यद् विशेषणं तत् आधेयतावच्छेदकम्। आधेय विशेषणं किम्? आधेयावच्छेदकं गन्धत्वं, गन्धत्वम्। एवञ्च गन्धत्वावच्छिन्ना आधेयता, है ना। यतोहि यथा गन्धः आधेयो भवति तथा शीतस्पर्शोऽपि आधेयो भवति, तथा उष्णस्पर्शोऽपि आधेयो भवति। अग्रे सा आधेय सः सोऽपि आधेयः, एषोऽपि आधेयः, तत्रापि आधेयता वर्तते, अत्रापि आधेयता वर्तते, परन्तु सा आधेयता शीतस्पर्शत्वेन विशिष्टा, एषा आधेयता गन्धत्वेन विशिष्टा इत्यर्थः। उष्णस्पर्शत्वेन विशिष्टा, विशिष्टः। तेजसि विद्यमान आधेयता, तेजसि विद्यमान, तेजसि उष्णस्पर्शे विद्यमान आधेयता उष्णस्पर्शत्वावच्छिन्ना, जले शीतस्पर्शे विद्यमान आधेयता शीतस्पर्शत्वावच्छिन्ना, एषा गन्धत्वावच्छिन्ना। पृथिवी गन्धवती, पृथिवी गन्धवती, गन्धवत्वं पृथिव्याः लक्षणम्। वस्तुतः पृथिव्यां तु पृथिवीत्वमेव अस्ति। पृथिवीत्ववत्वं पृथिव्याः लक्षणं, केवलं पृथिवीत्ववत्वं न, गन्धसमानाधिकरण पृथिवीत्ववत्वम्।
गंध समानाधिकरण द्रव्यत्व व्याप्या या जाति द्रव्यत्व जाति ही द्रव्य अस्ति नवसु द्रव्येषु द्रव्यत्व व्याप्या जाति चेत् पृथिवीत्वं जलत्वं तेजस्त्वं वायुत्वं सर्वं भवति गंध समानाधिकरणात् द्रव्यत्व व्याप्या जाति चेत् पृथिवीत्वमेव यतोहि द्रव्यत्व व्याप्या जाति जलत्वमपि भवति परन्तु जलत्वं शीतस्पर्शसमानाधिकरणात् द्रव्यत्व व्याप्या जाति अतः गंध समानाधिकरण द्रव्यत्व व्याप्या जाति चेत् पृथिवीत्वमेव पृथिवीत्ववत्वं तादृश जातिमत्वं पृथिव्याः लक्षणम् ज्ञायते पुनः एकवारं द्रव्यं द्रव्यत्वं वर्तते द्रव्यत्वं जातिः द्रव्यत्व जातिः कुत्र अस्ति द्रव्येषु नवसु वर्तते द्रव्यत्व व्याप्या व्याप्या नाम न्यूनदेशवृत्ति खलु द्रव्यत्वापेक्षया न्यूनदेशवृत्तिव्या जातिः का गन्धवत् पृथिवीत्वं पृथिवीत्वं जलत्वं तेजस्त्वम् इत्यादि द्रव्यत्व व्याप्या जातिः चेत् पृथिवीत्वमपि भवति गन्धत्वमपि भवति जलत्वमपि भवति पृथिवीत्वमपि भवति जलत्वमपि भवति तेजस्त्वमपि भवति गंध समानाधिकरण द्रव्यत्व व्याप्या जाति चेत् पृथ्वीत्वमेव गंध समानाधिकरण चेत् गंधेन सह विद्यमान द्रव्यत्व व्याप्या जाति किमर्थमिति चेत् यद्यपि जलत्वमपि द्रव्यत्व व्याप्या जातिः परन्तु जलत्व द्रव्यत्व व्याप्या जातिः गंध समानाधिकरण न शीतस्पर्श समानाधिकरण समानाधिकरण एवं द्रव्यत्व उष्णस्पर्शत्व जातिः यद्वर्तते तदपि द्रव्यत्व व्याप्या जातिः परन्तु उष्णस्पर्श समानाधिकरण तेजस्व जातिः उष्णस्पर्श समानाधिकरणा भवति अतः अत्र द्रव्यत्व व्याप्या जातिः इति तावदेव नोक्तम् किमुक्तम् गंध समानाधिकरण द्रव्यत्व व्याप्या जातिः इत्युक्तम् गंधः यस्मिन् अधिकरणे वर्तते तत्रैव विद्यमान समानाधिकरण द्रव्यत्व व्याप्या जातिः चेत् घटादिषु विद्यमान पृथिवीत्व जातिः तादृश पृथिवीत्व जातिमत्वं पृथिव्याः लक्षणम् समझ में आया तदेव उक्तम् गंध समानाधिकरण द्रव्यत्व व्याप्य जातिमत्वं पृथिव्याः लक्षणम् तदेव निरूपयति पश्यतु गंधत्वम् एव पृथिव्याः असाधारणधर्मः स एव धर्मः तस्य लक्षणं स एव धर्मः नाम गन्धत्वमेव तस्य धर्मः तदेव तस्य लक्षणं गन्धवत्वमेव तस्य लक्षणं गन्धः एव तस्य लक्षणं लक्षणं नाम असाधारणो धर्मः सः दूषणत्रयरहितः अतिव्याप्त्यव्याप्त्य असम्भवरूप दोषत्रये शून्यः असाधारणः धर्मः भवति लक्षणं दूषणत्रयं किम् अतिव्याप्ति अव्याप्ति असंभव त्रीणि दूषणानि अतिव्याप्तिः अव्याप्तिः असम्भवश्चेति एतानि पङ्क्तिं पश्यतु तत्रैव एवमस्ति यस्य यत् लक्षणं सः तस्यैव असाधारणधर्मः यस्य यत् लक्षणं सः तस्यैव असाधारणधर्मः अथवा असाधारणधर्मः एव तस्य लक्षणम् इतर साधारणः चेत् अतिव्याप्तिः
नाम इतरेण केन सह वर्तते चेत् सः अतिव्याप्तिः। शृङ्गित्वं केवलं गवि नास्ति, गोभिन्ने महिषे इतरेण सह अपि वर्तते। अतः शृङ्गित्वम् अतिव्याप्ति, शृङ्गित्वम् अतिव्याप्तं नाम शृङ्गित्वे अतिव्याप्तिरूपदोषः वर्तते। यद्यपि शृङ्गित्वम् असाधारणो धर्मः धर्मः स च धर्मः असाधारणो न भवति, कुतः अतिव्याप्तिग्रस्तत्वात्। साधारणधर्मो वर्तते, अ? साधारणधर्मो वर्तते, असाधारणधर्मो वर्तते। इतरसाधारणः महिषरूप इतरसाधारणः, गो इतर महिष साधारणः धर्मः। गोः शृङ्गित्वं लक्षणं महिषादौ अतिव्याप्तं स्वस्मिन्नेव एकदेशे अवर्तमानं भवति चेत् तदानीम् अव्याप्तं। स्वस्मिन्नेव गवी एव कुत्रचित् न भवति। यथा कपिलत्वं गौर्लक्षणं कपिलवर्णवत्वं, तदानीं श्वेतगवि अतिव्याप्तिः, रक्तगवि अव्याप्तिः। स्वस्मिन्नेव रक्तगविकपिलत्वं नास्ति, स्वस्मिन्नेव श्वेतगविकपिलत्वं नास्ति। अतः स्वस्मिन्नेव एकदेशे यदि लक्षणं न भवति तदानीम् अव्याप्तिः, न व्याप्तिः अव्याप्तिः। स्वेष्वेव लक्ष्येष्वेव एकत्र न भवति तदानीम् अव्याप्तिः। यदा गोः कपिलत्वं लक्षणं चेत् गोत्ववती श्वेतगविकपिलत्वं नास्ति, कपिलत्वाभावादव्याप्तम्। पङ्क्तिं पश्यति खलु? लक्ष्ये कुत्राप्यवर्तनं चेत् लक्षणस्य तत्र असम्भवः दोषः। लक्ष्यं यद्वर्तते तत्र कुत्रापि लक्ष्ये न भवति चेत् तदानीम् असम्भवः। लक्ष्यमात्र आवृत्तित्वं, लक्ष्ये संपूर्ण कुत्रापि न भवति। एकशफवत्वं, गवि कुत्रापि नास्ति। गौः सर्वोऽपि गौः द्विशफवान् द्विशफवती, चतुष्शफवती, द्विशफ शफद्वयं, खुरः द्विधा विभज्य भवति खलु एवं, खुरद्वयं भवति। அந்த குரம் பொளந்து இருக்கிறது, பிரிஞ்சிருக்கும், द्विशफः। एकशफवत्वं कुत्रापि गवि नास्ति। कुत्र अस्ति तर्हि? गर्दवादिषु वर्तते, अश्वादिषु वर्तते। अतः द्विशफवत्वं गौर्लक्षणम्, एकशफवत्वं कुत्रापि गवि नास्ति। अतः असम्भवः, सम्भवः एव नास्ति। यथा गोः एकशफवत्वम् एकशफवत्वाख्यं दूषणं कुत्रापि लक्ष्ये एव तादृशत्वस्य अदर्शनात् असम्भवः, तर्हि दूषणत्रयरहितं लक्षणं गोः कीदृशं स्यात्? दूषणत्रयरहितं लक्षणं किं स्यात्? यत् एकशफवत्वं तत्तु शास्नादि तत्तु शास्नादिमत्वं। शास्ना नाम गंगात्वक्, शास्नावत्वं। शास्ना गवि एव वर्तते, गोभिन्ने महिषादिषु कुत्रापि नास्ति। गवां मध्ये एव एकदेशे नास्ति इति वक्तुं न शक्यते, सर्वत्रापि गोषु वर्तते। अतः एकशफवत्वं अतः शास्नावत्वं गोः लक्षणम्। यतः तस्मिन् लक्षणे अव्याप्तिरपि दोषो नास्ति, अतिव्याप्तिरूपदोषोऽपि नास्ति, असम्भवरूपस्तु दोषः सर्वथा नास्ति। दोषत्रयरहितः असाधारणः धर्मः एषः, अतः तत् तस्य लक्षणम्। स एव असाधारणः धर्मः गजतुरग
गजतुरकाद्यपेक्षया गां व्यावर्तयति गजः तत्रापि एकशब्दत्वं नास्ति तुरगः अश्वः तत्रापि शासनावत्वं नास्ति गर्दभः तत्रापि शासनावत्वं नास्ति महिषः तत्रापि शासना नास्ति कुक्कुरः अतः तान् सर्वान् अपि गजतुरगादीन् सर्वान् अपि व्यावर्त्य पृथक् कृत्य गाम् अस्मत्कृते परिचाययति असाधारणधर्मेण अनेन शासनावत्वेन व्यावृत्तिः व्यावर्त्या इत्युक्तं खलु किं का नाम व्यावृत्तिः नाम इतरभेदः इतरात् भेदं कृत्वा दर्शयति लक्षणम् अतः असाधारणधर्मः व्यावर्तकः भवति व्यावर्त्यते अनेन इति व्यावर्तकः लक्षणेन व्यावर्त्यते लक्षणम् असाधारणधर्मः तेन धर्मेण अन्येभ्यः इतरेभ्यः व्यावर्त्य पृथक् कृत्य भेदं कृत्वा भिन्नं कृत्वा अस्मत्कृते उपदर्शयति अतः अयम् असाधारणधर्मः भेदकः भवति व्यावर्तकः भवति लक्षणस्य किं प्रयोजनमिति चेत् व्यावृत्तिः प्रयोजनं केवलं व्यावृत्तिः न व्यवहारोऽपि प्रयोजनं व्यावर्तिः भवति चेत् भेदो भवति चेत् भेदं कृत्वा किं क्रियते व्यावृत्तिं कृत्वा व्यवह्रियते मनुष्यं प्राणिभ्यः व्यावर्त्य व्यवह्रियते अतः व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनं व्यावृत्तिः प्रयोजनं व्यावर्त्य व्यवहारः पृथक्कृत्य व्यवहारः लक्षणस्य प्रयोजनम् असाधारणधर्मग्रहणेन किं प्रयोजनमिति चेत् व्यवहारः सम्यक् भवति व्यावृत्तिव्यवहारो वा लक्षणस्य प्रयोजनम् तदुक्तं व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम् चत्वारिंशः एव अवशिष्टाः सन्ति एवं गन्धपृथिवीग्रन्थं परिसमाप्य अग्रे जलग्रन्थः चत्वारि एव निमिषाः नाम जलस्य निरूपणं करोति शीतस्पर्शवत्याः आपः इत्यादिना तत् अग्रिमे वर्गे आलोकयामः यतोहि निमेषचतुष्टये वा किमपि वा अवशिष्टं तस्य एतद्भागस्य पारायणं करोतु नवद्रव्याणां लक्षणविवेचनं मूलं गन्धवत्वं पृथिव्याः लक्षणं मूलं तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि न वैव पृथिवी तत्र गन्धवती पृथिवी सा द्विविधा नित्या अनित्या च नित्या परमाणुरूपा नित्या कार्यरूपा अनित्या कार्यरूपा पुनस्त्रिविधा शरीरेन्द्रियविषयभेदात् शरीरमस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं तच्च नासाग्रवर्ती विषयो मृत्पाषाणादिः गन्धवत्वं पृथिव्याः लक्षणं लक्ष्या पृथिवी पृथिवीत्वं लक्ष्यतावच्छेदकं पृथिवीत्वावच्छिन्ना लक्ष्यता द्रव्यत्वव्याप्य जातिमत्वं पृथिव्याः लक्षणं गन्धवत्वम् एव पृथिव्याः असाधारणधर्मः स एव धर्मः तस्याः तस्याः लक्षणं लक्षणं नाम दूषणत्रयरहितः धर्मः त्रीणि दूषणानि यथा अतिव्याप्तिः अव्याप्तिः असम्भवः इति यस्य यत् लक्षणं सः तस्य एव असाधारणः धर्मः इतः साधारणः चेत् अतिव्याप्तिः गोः शृङ्गित्वं लक्षणं महिषादौ अतिव्याप्तं स्वस्मिन् एव एकदेशे व्यावर्तमानं चेत् अव्याप्तं लक्षणं यथा गोः कपिलत्वं लक्षणं चेत् गोत्ववती श्वेतगवी कपिलत्वाभावात् अव्याप्तं लक्ष्ये कुत्रापि न प्रवर्तमानं चेत् लक्षणस्य तत्र असम्भवाख्यं दूषणं यथा गोः एकशफवत्वं दूषणं कुत्रापि लक्ष्ये एव
तादृशत्वस्य अदर्शनात् असम्भवः। तर्हि दूषणत्रयरहितं लक्षणं गोः कीदृशं स्यात्? तत्तु सास्नादिमत्वम् एव। एतदेव दूषणत्रयरहितं स एव च असाधारणधर्मः। गजु गज गजतुरग गजतुरगाद्यापेक्षया गां व्यावर्तयति। व्यावृत्तिः नाम इतरभेदः। लक्षणस्य मुख्यं प्रयोजनम् एव व्यावृत्तिः। तदुक्तं व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम् इति। श्रीमते ओके, राधे कृष्ण। रिकॉर्ड बंद करो।